Good morning, everyone. Morning, everyone. Please mute yourself. We now Now, begin the chanting of Vishnu Sahasranamam with the Dhyana Shlokas. Om Shuklam Baradharam Vishnum Shashivarnam Chaturbhujam Prasanna Dhyayet Sarva Vighnopashantaye Narayanan Namaskritya Naranchaiva Narottamam Devim Saraswatim Vyasam Tato Jayamudirayet Vyasam Vasishthanaptaram Shakteh Pautramakalmasham Parasharatmajam Vande Shukatatam Taponidhim व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ओं नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत श्रीयुधिष्ठिर उवाच किमेकं दैव तन्लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुः जन्म संसारबन्धनात् श्री भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चे नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यः मंगलानां च मंगलं दैवतं दैवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवः भगवान् देवकी सुतः अमृतांशुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् ओम अस्य श्री विष्णोर् दिव्य सहस्रनाम स्तोत्र महामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्री महाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकी नंदन सृष्टेति शक्तिः उद्भवः क्षोभनो देव इति परमो मंत्रः शंख भृन्नन्दकी चक्रीति कीलकं शार्ङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्री विश्वरूप इति ध्यानं श्री महाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः अथ ध्यानम् क्षीरोदन्वत् प्रदेशे शुचिमणि विलसत् सैकते मौक्तिकानां माला क्लिप्तासनस्त
माला क्लिप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भुः पादौ यस्य नाभिर्वियदसुरनीलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरौद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरकः गोभोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ओं नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिगृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनम् अम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। Now we move on to the 1000 names of Shri Mahavishnu. Om Vishwam Vishnurvashatkarah Bhutavya Bhavat Prabhuः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्ठस्थविरो ध्रुवः अग्राय शाश्वतकृष्णः लोहिताक्षः प्रतद्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहत् संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिश्चुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंशः चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरुज्जितः अतीन्द्रः संग्रहः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्य सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा
सहस्राक्ष सहस्रपात आवर्तमो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवत्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतिः साधुः जन्युर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत् शुचिः सिद्धार्थः सिद्ध संकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतस्येतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत् युगावत्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नौषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रार्थितः प्राणः प्राणदो वासवानुजः अपाम्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कंद स्कंदधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारनस्तारः शूरशौर्यजनेश्वरः अनुकूलशतावत्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महर्धरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरतः मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषप्राणः प्राणद प्रणव पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनकालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री शमः क्षमः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुकृत् मनोहरो जितक्रोधः वीरबाहुर्विदारणः स्वापनसोषो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरात्तनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषत्तमः विनयोजय सत्यसन्धः दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुंदो मितविक्रमः अंभो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदशदशाध्यक्षः महाशृंगकृतान्तकृत् महावराहो गोविन्दः शुशेन कनकांगदी गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः वेदास्वाङ्गोचितकृष्णः दृढः संकर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुः दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः ऋसामासामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तः निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदश्रष्टः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः
अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपति श्रीमताम्बरः श्रीधर श्रीश श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वच्छ स्वंगशतानन्दः नंदित ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्न सर्वतश्चक्षुः अनीश शाश्वत स्थिरः भूषयो भूषणो भूतिः विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नोमित विक्रमः कालनेमिनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवकेशिहा हरिः कामदेव कामपालः कामी कांतकृतागमः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विगद्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरनामयाः मनोजवस्थितकरः वसुरेता वसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्यामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दुप्तः दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकत्सवक्किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथः माधव भक्तवत्सलः सुवर्णवर्णो हेमांगः परांगश्चंदनांगदी वीरः विषमशून्यः घृताशीरचलच्चलः अमानीमानुदोमान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोदुतिधरः सर्वशस्त्रभृतांबरः प्रग्रहो निग्रहो व्यग्रः नैकशृंगो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदः रत्ननाभ सुलोचनः अर्को वाजसनशृंगी जयन्तः सर्वविजयी सुवर्ण बिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाग्रदो महागर्तः महाभूतो महानिधिः कुमुद कुंदर कुंदः पर्जन्य पावनो नीलः अमृतांशोऽमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभ स्मृत सिद्धः चतुर्जिच्छत्रुतापनः न्यग्रोधोदुम्बरोश्वत्थः चाणूरान्ध्रनिषूदनः सहस्राक्षि सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरेण घोचिन्त्यः भयकृद्भयनाशनः अनुबृहत्कृशस्थूलः गुणभृन्निर्गुणो महान् अधृतस्वाधृतस्वास्यः प्रागोंशोंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदः दंडो दमितादमः अपराजितः सद्वसहः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग् विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनंतो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अणिविण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्र कुंडली चक्री विक्रम योजित शासनः शब्दातिक शब्दसहः शिशिर शर्वरीकरः अक्रूर पेशलो दक्षः दक्षिणः क्षमिनाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीः जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन जन्मादिः भीमो भीमपराक्रमः आधार निलयो धाता पुष्पहास प्रजागरः ऊर्ध्वग सत्पथाचारः प्राणद प्रणवपनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः
तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्थरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नम् अन्नादयेव च आत्मयोनिः स्वयं जातः वैखानः सामगायिनः देवकीनन्दनः स्रष्टा श्रुतिशपापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः इति. We repeat this verse thrice. वनमाली गदीशार्गी शंखी चक्री च नंदकी श्रीमान नारायणो विष्णुः वासुदेवोऽभिरक्षतु. वनमाली गदीशार्गी शंखी चक्री च नंदकी श्रीमान नारायणो विष्णुः वासुदेवोऽभिरक्षतु. वनमाली गदीशार्गी शंखी चक्री च नंदकी श्रीमान नारायणो विष्णुः वासुदेवोऽभिरक्षतु. श्री वासुदेवोऽभिरक्षतु. ओम नमः इति. Now we move on to the Palashruti. Shri Bhishma Uvacha Itidam Kirtaniyasya Keshavasya Mahatmanah Namnam Sahasram Divyanam Asheshena Prakirtitam Yayidam Shrunuyan Nityam Yaschapi Parikirtayet Nashubham Prapnuyat Kinchit Somutreha Chamanavah Vedantago Brahmanasyat Kshatriyo Vijayi Bhavet वैश्यो धन समृद्ध स्यात् शूद्र सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजां भक्तिमान् यस्य दोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नां एतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मत्यः वासुदेवपरायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते. इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्तिः श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौस चन्द्रार्क नक्षत्रा खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वं सयोक्षरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभवो धर्मः धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुक् अव्ययः. इमं स्तवं भगवतः विष्णुर्व्यासेन कीर्तितं पत्यदे इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम्. ओम नमः इति. अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन. श्री भगवान् उवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहम् एकेन श्लोकेन स्तुत एव न संशयः सुत एव न संशय. ओम नमः इति. व्यास उवाच वासनाद् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि
वासुदेव नमोस्तुते श्री वासुदेव नमोस्तुत ओम नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो. We repeat this verse thrice. ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने. श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने. श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने. श्रीराम नाम वरानन ओम नमः इति. ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः. सहस्रकोटियुगधारिणे ओम नमः इति. संजय उवाच यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम. श्री भगवान् उवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं. परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे. आर्ता विषण्णा शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखाः सुखिनो भवन्ति. कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकटी स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि इति श्री विष्णु दिव्य सहस्रनाम स्तोत्रम संपूर्णम्. ओम तत्सत्. Now we proceed to கோளறுபதிகம். வேயுறு தோழி பங்கன் விடமுண்ட கண்டன் மிக நல்ல வீணை தடவி மாசரு திங்கள் கங்கை முடிமேல் அணிந்து என் உளமே புகுந்த அதனால் ஞாயிறு திங்கள் செவ்வாய் புதன் வியாழன் வெள்ளி சனி பாம்பிரண்டும் உடனே ஆசரு நல்ல நல்ல அவை நல்ல நல்ல அடியார் அவர்க்கு மிகவே எம்பொடு கொம்பொடாமை இவை மார்பிலங்க எரு தேரி ஏழை